चरकसंहिता चिकित्सास्थानं सप्तमोऽध्यायः कुष्ठचिकित्सितम्। अथातः कुष्ठचिकित्सितं व्याख्यास्यामः इति स्माह भगवान् आत्रेयः। हेतुं द्रव्यलिङ्गं कुष्ठानामाश्रयं प्रशमनै च शृण्वग्निवेश सम्यग् विशेषतः स्पर्शनघ्नानाम् विरोधीन्यन्नपानानि द्रवस्निग्धगुरूणि च भजतामागतान् छर्दिं वेगांश्चान्यान् प्रतिघ्नताम् व्यायाममतिसन्तापमतिभुक्त्वोपसेविनां शीतोष्णलङ्घनाहारान् क्रमं मुक्त्वा निषेविणां घर्मश्रमभयार्तानां द्रुतं शीताम्बुसेविनाम् अजीर्णाद्यशिनां चैव पञ्चकर्मापचारिणां नवान्नदधिमत्स्यातिलवणाम्लनिषेविणां माषमूलकपिष्टान्नतिलक्षीरगुडाशिनां व्यवायै चाप्यजीर्णेन्ने निद्रायै च भजतां दिवा विप्रान् गुरून् दर्शयतां पापं कर्म च कुर्वताम् वातादयस्त्रयो दुष्टास्त्वग्रक्तं मांसमम्बु च दूषयन्ति सकुष्ठानां सप्तको द्रव्यसङ्ग्रहः। अतः कुष्ठानि जायन्ते सप्त चैकादशैव च न चैकदोषजै किञ्चित् कुष्ठं समुपलभ्यते। स्पर्शाज्ञत्वमतिस्वेदो न वा वैवर्ण्यमुन्नतिः कोठानाल्लोमहर्षश्च कण्डूस्तोदः श्रमः क्लमः व्रणानामधिकं शूलं शीघ्रोत्पत्तिश्चिरस्थितिः दाहः सुप्ताङ्गता चेति कुष्ठलक्षणमग्रजम्। अत ऊर्ध्वमष्टादशानां कुष्ठानां कपालोदुम्बरमण्डलर्ष्यजिह्व पुण्डरीक सिद्मकाकणैककुष्ठचर्माख्य किटिम विपादिकालसकदद्रुचर्मदल पामा विस्फोटक शतारुर्विचर्चिकानां लक्षणानि उपदेक्ष्यामः। कृष्णारुणकपालाभं यद्रूक्षं परुषं तनु कापालन्तोदबहुलं तत्कुष्ठं विषमं स्मृतम् दाहकण्डूरुजारागपरीतं लोमपिञ्जरम् उदुम्बरफलाभासं कुष्ठमौदुम्बरं विदुः श्वेतं रक्तं स्थिरं स्त्यानं स्निग्धमुत्सन्नमण्डलं कृच्छ्रमन्योन्यसंसक्तं कुष्ठं मण्डलमुच्यते। कर्कशं रक्तपर्यन्तमन्तः श्यावं सवेदनं यदृश्यजिह्वासंस्थानं ऋष्यजिह्वं तदुच्यते। सश्वेतं रक्तपर्यन्तं पुण्डरीकदलोपमं सोत्सेधं च सदाहं च पुण्डरीकं तदुच्यते। श्वेतं ताम्रं तनु च यद्रजो घृष्टं विमुच्यति अलाबूपुष्पवर्णं तत् सिद्मं प्रायेण चोरसि यत्काकणन्तिकावर्णमपाकं तीव्रवेदनं त्रिदोषलिङ्गं तत्कुष्ठं काकणं नैव सिद्ध्यति इति सप्तमहाकुष्ठानि। अस्वेदनं महावास्तु यन्मत्स्यशकलोपमं तदेककुष्ठं चर्माख्यं बहलं हस्तिचर्मवत् श्यावं किणखरस्पर्शं परुषं किटिमं स्मृतं वैपादिकं पाणिपादस्फुटनं तीव्रवेदनम् कण्डूमद्भिः सरागैश्च गण्डैरलसकैचितं सकण्डूरागपिडकं दद्रुमण्डलमुद्गतम् रक्तं सकण्डुसस्फोटं सरुग्दलति चापि यत् तच्चर्मदलमाख्यातं संस्पर्शासहमुच्यते। पामाश्वेतारुणश्यावाः कण्डूलाः पिडकाभृशं स्फोटाः श्वेतारुणाभासो विस्फोटाः स्युस्तनुत्वचः
रक्तं श्यावं सदाहार्ति शतारुः स्याद्बहुव्रणं सकण्डुः पीडका श्यावा बहुस्रावा विचर्चिका इत्येकादश क्षुद्रकुष्ठानि। वातेऽधिकतरे कुष्ठं कापालं मण्डलं कफे पित्ते त्वौदुम्बरं विद्यात् काकणन्तु त्रिदोषजम्। वातपित्ते श्लेष्मपित्ते वातश्लेष्मणि चाधिके ऋष्यजिह्वं पुण्डरीकं सिद्मकुष्ठै च जायते। चर्माख्यमेककुष्ठै च किटिमं सविपादिकं कुष्ठै चालसकै ज्ञेयं प्रायो वातकफाधिकम्। पामाशतारुर्विस्फोटन् ददृश्चर्मदलं तथा पित्तश्लेष्माधिकं प्रायः कफप्राया विचर्चिका। सर्वं त्रिदोषजै कुष्ठं दोषाणान्तु बलाबलं यथा स्वैर्लक्षणैर्बुद्ध्वा कुष्ठानां क्रियते क्रिया। दोषस्य यस्य पश्येत् कुष्ठेषु विशेषलिङ्गमुद्रिक्तं तस्यैव शमं कुर्यात् ततः परै चानुबन्धस्य। कुष्ठविशेषैर्दोषा दोषविशेषैः पुनश्च कुष्ठानि ज्ञायन्ते तैर्हेतुर्हेतुस्तांश्च प्रकाशयति। रौक्षं शोषस्तोदः शूलं सङ्कोचनं तथायामः पारुष्यं खरभावो हर्षः श्यावारुणत्वं च। कुष्ठेषु वातलिङ्गं दाहो रागः परिस्रवः पाकः विस्रो गन्धक्लेदस्तथाङ्गपतनै च पित्तकृतम्। शैत्यं शैत्यं कण्डुः स्थैर्यै चोत्सेधगौरवस्नेहाः कुष्ठेषु तु कफलिङ्गै जन्तुभिरभिभक्षणं क्लेदः। सर्वैर्लिङ्गैर्युक्तं मतिमान् विवर्जयेदबलं तृष्णादाहपरीतं शान्ताग्निजन्तुभिर्जग्धम्। वातकफप्रबलं यद्यदेकदोषोल्बणं न तत्कृच्छ्रं कफपित्तवातपित्तप्रबलानि तु कृच्छ्रसाध्यानि। वातोत्तरेषु सर्पिर्वमनं श्लेष्मोत्तरेषु कुष्ठेषु पित्तोत्तरेषु मोक्षो रक्तस्य विरेचनै चाग्रे। वमनविरेचनयोगाः कल्पोक्ताः कुष्ठिनां प्रयोक्तव्याः प्रच्छन्नमल्पे कुष्ठे महति च शस्तं शिराव्यधनम्। बहुदोषः संशोध्य कुष्ठी बहुशोऽनुरक्षता प्राणान् दोषे ह्यतिमात्रऋते वायुर्हन्यादबलमाशु। स्नेहस्य पानमिष्टं शुद्धे कोष्ठे प्रवाहिते रक्ते वायुर्हि शुद्धकोष्ठं कुष्ठिनमबलं विशति शीघ्रम्। दोषोत्क्लिष्टे हृदये वाम्यः कुष्ठेषु चोर्ध्वभागेषु कुटजफलमदनमधुकैः सपटोलैर्निम्बरसयुक्तैः। शीतरसः पक्वरसो मधूनि मधुकै च वमनानि कुष्ठेषु त्रिवृता दन्ति त्रिफला च विरेचने शस्ता। संवीरकन्तुषोदकमालोडनमासवाश्च सीधूनि शंसन्त्यधोहराणा यथा विरेकं क्रमश्चेष्टः। दार्वी बृहती सेव्यैः पटोलपिचुमर्दमदनकृतमालैः सस्नेहैरास्थाप्य कुष्ठी सकलिङ्गयवमुस्तैः। वातोल्बणं विरिक्तं निरूढमनुवासनार्हमालक्ष्य फलमधुकनिम्बकुटजैः सपटोलैः साधयेत् स्नेहम्। सैन्धवदन्ती मरिचं फणिज्जकः पिप्पलीकरैजफलं नस्यं स्यात् सविडङ्गं कृमिकुष्ठकफप्रकोपघ्नम्। वैरेचनिकैर्धूमैः श्लोकस्थाने ऋतैः प्रशाम्यन्ति कृमयः कुष्ठकिलासाः
प्रयोजितैरुत्तमाङ्गस्थाः स्थिरकठिनमण्डलानां स्विन्नानां प्रस्तरप्रणाळीभिः कूर्चैर्विघट्टितानां रक्तोत्क्लेशोपनेतव्यः आनूपवारिजानां मांसानां पोट्टलैः सुखोष्णैश्च स्विन्नोत्सन्नं विलिखेत् कुष्ठं तीक्ष्णेन शस्त्रेण रुधिरागमार्थमथवा शृङ्गालाबूनि योजयेत् कुष्ठे प्रच्छितमल्पं कुष्ठं विरेचयेद्वा जलौकोभिः ये लेपाः कुष्ठानां युज्यन्ते निर्हृतास्त्रदोषाणां संशोधिताशयानां सद्यः सिद्धिर्भवेत्तेषाम् येषु न शस्त्रं क्रमते स्पर्शेन्द्रियनाशनानि यानि स्युः तेषु निपात्यः क्षारो रक्तं दोषं च विस्राव्य पाषाणकठिनपरुषे सुप्ते कुष्ठे स्थिरे पुराणे च पीतागदस्य कार्यो विषैः प्रदेहो गदैश्चानु स्तब्धानि सुप्तसुप्तान्यस्वेदनकण्डुलानि कुष्ठानि कूर्चैर्दन्तीत्रिवृता करवीरकरञ्जकुटजानां जात्यर्कनिम्बजैर्वा पत्रैः शस्त्रैः समुद्रफेनैर्वा घृष्टानि गोमयैर्वा ततः प्रदेहैः प्रदेह्यानि मारुतकफकुष्ठघ्नं कर्मोक्तं पित्तकुष्ठिनां कार्यं कफपित्तरक्तहरणं तिक्तकषायैः प्रशमनैः च सर्पिंषि तिक्तकानि च यच्चान्यद्रक्तपित्तनुत्कर्म बाह्याभ्यन्तरमग्र्यं तत्कार्यं पित्तकुष्ठेषु दोषाधिक्यविभागादित्येतत्कर्म कुष्ठनुत्प्रोक्तं वक्ष्यामि कुष्ठशमनं प्रायस्त्वग्दोषसामान्यात् दार्वीरसायजनं वा गोमूत्रेण प्रबाधते कुष्ठम् अभया प्रयोजिता वा मासं सव्योषगुडतैला मूलं पटोलस्य तथा गवाक्ष्याः पृथक् पलांशं त्रिफला त्वचश्च स्यात्त्रायमाणा कटुरोहिणी च भागार्धिका नागरपादयुक्ता पलन्तथैषां सहचूर्णितानां जले श्रुतं दोषहरं पिबेन्ना जीर्णे रसैर्धन्वमृगद्विजानां पुराणशाल्योदनमादधीत कुष्ठानि शोभं ग्रहणी प्रदोषम् अर्शांसि कृच्छ्राणि हलीमकै च षड्रात्रयोगेन निहन्ति चैष हृद्बस्तिशूलं विषमज्वरै च मुस्तं व्योषं त्रिफला मैजिष्ठा दारुपञ्चमूल्यौ द्वे सप्तच्छदनिम्बत्वक् सविशालश्चित्रको मूर्वा चूर्णं तर्पणभागैर्नवभिः संयोजितं समध्वाज्यं सिद्धं कुष्ठनिबर्हणमेतत् प्रायोगिकं भक्ष्यम् श्वयथुं सपाण्डुरोगं श्वित्रं ग्रहणी प्रदोषमर्शांसि ब्रध्नभगन्धरपीडका कण्डूकोठांश्च विनिहन्ति इति मुस्तादिचूर्णम् त्रिफलातिविषा कटुका निम्बकलिङ्गकवचापटोलानां मागधिका रजनीद्वय पद्मकमूर्वा विशालानां भूनिम्बपलाशानां दद्याद्विपलं ततस्त्रिवृद्विगुणा तस्याश्च पुनर्ब्राह्मी तच्चूर्णं सुप्तिनुत्परमम् लेलीतकप्रयोगो रसेन जात्याः समाक्षिकः परमः सप्तदशकुष्ठघाती माक्षिकधातुश्च मूत्रेण श्रेष्ठं गन्धकयोगात् सुवर्णमाक्षिकप्रयोगाद्वा सर्वव्याधिनिबर्हणमद्यात् कुष्ठीरसं च निगृहीतम् वज्रशिलाजतुसहितं सहितं वा योगराजेन सर्वव्याधिप्रशमनमद्यात् कुष्ठी निगृह्य नित्यं च खदिरसुरदारुसारं श्रपयित्वा तद्रसेन तोयार्थः
क्षौद्रप्रस्थे कार्यः कार्ये ते चाष्टपलिके च तत्रायश्चूर्णानामष्टपलं प्रक्षिपेत् तथा मूनि त्रिफलैले त्वं मरीचं पत्रं कनकं च कर्षांशम् मत्स्यण्डिका मधुसमा तन्मासै जातमायसे भाण्डे मध्वासवमाचरतः कुष्ठकिलासे शमय्यातः इति मध्वासवः। खदिरकषायद्रोणं कुम्भे घृतभाविते समावाप्य द्रव्याणि चूर्णितानि च षट्पलिकान्यत्र देयानि त्रिफलाव्योषविडङ्ग रजनीमुस्ताटरूषकेन्द्रयवाः सौवर्णी च तथा त्वक् छिन्नरुहा चेति तन्मासम् निदधीतधान्यमध्ये प्रातः प्रातः पिबेत्ततो युक्त्या मासेन महाकुष्ठं हन्त्येवाल्पन्तु पक्षेण अर्षः श्वासभगन्धर कासकिलासप्रमेहशोषांश्च नाभवति कनकवर्णः पीत्वारिष्टं कनकबिन्दुम् इति कनकबिन्ध्वरिष्टम्। कुष्ठेष्वनिलकफकृतेष्वेवं पेयस्तथापि पैत्तेषु कृतमालक्वाथश्चाप्येष विशेषात् कफकृतेषु त्रिफलासवश्च गौडः सचित्रकः कुष्ठरोगविनिहन्ता क्रमुकदशमूलदन्ती वराङ्गमधुयोगसंयुक्तः लघूनि चान्नानि हितानि विद्यात् कुष्ठेषु शाकानि च तिक्तकानि भल्लातकैः सत्रिफलैः सनिम्बैर्युक्तानि चान्नानि घृतानि चैव पुराणधान्यान्यथ जाङ्गलानि मांसानि मुद्गाश्च पटोलयुक्ताः शस्ता न गुरुवम्लपयोदधीनि नानूपमत्स्या न गुडतिलाश्च एलाकुष्ठं दार्वी शतपुष्पाचित्रको विडङ्गश्च कुष्ठालेपनमिष्टं रसायजनैः चाभया चैव चित्रकमेलां बिम्बीं वृषकं त्रिवृदर्कनागरकं चूर्णीकृतमष्टाहं भावयितव्यं पलाशस्य क्षारेण गवां मूत्रस्रुतेन तेनास्य मण्डलान्याशु भिद्यन्ते विलयन्ति च लिप्तान्यर्काभितप्तानि मांसी मरीचल्लवणं रजनीतगरं सुधागृहाद्धूमः मूत्रं पित्तं क्षारः पालाशः कुष्ठः लेपः त्रपुसीसमयश्चूर्णं मण्डलनुत्फल्गुचित्रकौ बृहति गोधारसः सलवणो दारु च मूत्रै च मण्डलनुत् कदलीपलाशपाटली निचुलक्षाराम्भसा प्रसन्नेन मांसेषु तोयकार्यं पिष्टे च किण्वे च तैर्मेदकः सुजातः किण्वैर्जनितं प्रलेपनं शस्तं मण्डलकुष्ठविनाशनमातपसंस्थं कृमिघ्नैः च मुस्तं मदनं त्रिफला करैज आरग्वधकलिङ्गयवाः दार्वी ससप्तपर्णा स्नानं सिद्धार्थकं नाम एष कषायो वमनं विरेचनं वर्णकस्तथोद्घर्षः त्वग्दोषकुष्ठशोफप्रबाधनः पाण्डुरोगघ्नः कुष्ठं करैञ्जबीजान्येडगजः कुष्ठसूदनो लेपः प्रपुन्नाडबीजसैन्धवरसायञ्जनकपित्थलोध्राश्च श्वेतकरवीरमूलं कुटजकरञ्जयोः फलं त्वचोदार्व्याः सुमनः प्रवालयुक्तो लेपः कुष्ठापः सिद्धः लोध्रस्य धातकीनां वत्सकबीजस्य नक्तमालस्य कल्कश्च मालतीनां कुष्ठेषून्मर्दनालेपौ शैरीषी त्वक्पुष्पं कार्पास्या राजवृक्षपत्राणि पिष्टा च काकमाची चतुर्विधः कुष्ठनुल्लेपः इति लेपाः दार्व्यारसायञ्जनस्य च निम्बपटोलस्य खदिरसारस्य आरग्वधवृक्षयोस्त्रिफलायाः सप्तपर्णस्य
इति षट्कषाययोगाः कुष्ठघ्नाः सप्तमश्च तिनिशस्य स्नाने पाने च हितास्तथाष्टमश्चाश्वमारस्य आलेपनं प्रघर्षणमवचूर्णनमेत एव च कषायाः तैलघृतपाकयोगे चेष्यन्ते कुष्ठशान्त्यर्थम् त्रिफलानिम्बपटोलं मञ्जिष्ठारोहिणी वचारजनी एष कषायोऽभ्यस्तो निहन्ति कफपित्तजं कुष्ठम् एतैरेव च सर्पिः सिद्धं वातोल्बणै जयति कुष्ठम् एष च कल्पोदिष्टः खदिरासनदारुनिम्बानाम् कुष्ठार्कतुत्थकट्फलमूलकबीजानि रोहिणीकटुका कुटजफलोत्पलमुस्तं बृहतीकरवीरकासीसम् एडगजनिम्बपाठा दुरालभा चित्रको विडङ्गश्च तिक्तालाबुकबीजं कम्पिल्लकसर्षपौ वचा दार्वी एतैस्तैलं सिद्धं कुष्ठघ्नैयोग एष चालेपः उद्वर्तनं प्रघर्षणमवचूर्णनमेष एवेष्टः श्वेतकरवीरकरसो गोमूत्रै चित्रको विडङ्गश्च कुष्ठेषु तैलयोगः सिद्धोऽयं सम्मतो भिषजाम् इति श्वेतकरवीराद्यन्तैलम् श्वेतकरवीरपल्लवमूलत्वग्वत्सको विडङ्गश्च कुष्ठार्कमूलसर्षपशिघ्रुत्वग्रोहिणीकटुका एतैस्तैलं सिद्धं कल्कैः पादांशिकैर्गवां मूत्रं दत्त्वा तैलचतुर्गुणमभ्यङ्गात् कुष्ठकण्डूघ्नम् इति श्वेतकरवीरपल्लवाद्यन्तैलम् तिक्तालाबुकबीजं द्वे तुत्थे रोचना हरिद्रे द्वे बृहतीफलमेरण्डः सविशालश्चित्रको मूर्वा कासीसहिङ्गुशिघ्रुत्र्यूषणसुरदारुतुम्बुरुविडङ्गं लाङ्गलकं कुटजत्वक् कटुकाख्या रोहिणी चैव सर्षपतैलं कल्कैरेतैर्मूत्रे चतुर्गुणे साध्यं कण्डूकुष्ठविनाशनमभ्यङ्गान् मारुतकफहन्तृ इति तिक्तेक्ष्वाक्वादितैलम् कनकक्षीरीशैला भार्गीदन्त्याः फलानि मूलै च जातीप्रवालसर्षपलशुनविडङ्गं करैञ्जत्वक् सप्तच्छदार्कपल्लवमूलत्वं निम्बचित्रकास्फोताः गुञ्जैरण्डं बृहती मूलकसुरसार्जकफलानि कुष्ठं पाठामुस्तन् तुम्बुरुमूर्वावचाः सषड्ग्रन्थाः एडगजकुटजशिघ्रुत्र्यूषणभल्लातकक्षवकाः हरितालमवाक्पुष्पी तुत्थं कम्पिल्लकोऽमृतासंज्ञः सौराष्ट्रीकासीसन् दार्वीत्वक्सर्जिकालवणम् कल्कैरेतैस्तैलं करवीरमूलपल्लवकषाये सार्षपमथवा तैलं गोमूत्रचतुर्गुणं साध्यम् स्थाप्यं कटुकालाबुनि तत्सिद्धन्तेन मण्डलान्याशु भिन्द्याद्भिषगभ्यङ्गात् कृमीश्च कण्डूञ्च विनिहन्यात् इति कनकक्षीरीतैलम् कुष्ठन्तमालपत्रं मरिचं समनःशिलं सकासीसं तैलेन युक्तमुषितं सप्ताहं भाजने ताम्रे तेनालिप्तं सिद्मं सप्ताहाद्व्येति तिष्ठतो घर्मे मासान्नवं किलासं स्नानं मुक्त्वा विशुद्धतनोः इति सिद्मे लेपः सर्षपकरैञ्जकोशातकीनां तैलान्यथेङ्गुदीनां च कुष्ठेषु हितान्याहुस्तैलं यच्चापि खदिरसारस्य जीवन्ती मञ्जिष्ठा दार्वी कम्पिल्लकः पयस्तुत्थम् एष घृततैलपाकः सिद्धः सिद्धे च सर्जरसः देयः समधूच्छिष्टो विपादिका तेन शाम्यते भ्यक्ता
चर्मैककुष्ठकिटिमं कुष्ठं शाम्यत्यलसकै च इति विपादिकाहरघृततैले। किण्वं वराहरुधिरं पृथ्वीका सैन्धवै च लेपः स्यात् लेपो योज्यः कुस्तुम्बुरूणि कुष्ठै च मण्डलनुत्। पूतीकदारुजटिलाः पक्वसुरा क्षौद्रमुद्गपर्ण्यौ च लेपः सकाकनासो मण्डलकुष्ठापहः सिद्धः। चित्रकशोभाञ्जनकौ गुडूच्चपामार्गदेवदारूणि खदिरोधवश्च लेपः श्यामा दन्ती द्रवन्ती च। लाक्षारसाञ्जनैलाः पुनर्नवाचेति कुष्ठिनो लेपाः दधिमण्डयुताः सर्वे देयाः षण्मारुतकफकुष्ठघ्नाः। एडगजकुष्ठसैन्धवसौवीरकसर्षपैः कृमिघ्नैश्च कृमिकुष्ठमण्डलाख्यन् दद्रुकुष्ठै च शममुपैति। एडगजः सर्जरसो मूलकबीजै च सिद्मकुष्ठानां काञ्जिकयुक्तं तु पृथङ् मतमिदमुद्वर्तनल्लेपाः। वासात्रिफलापाने स्नाने चोद्वर्तने प्रलेपे च बृहती सेव्यपटोलाः ससारिवा रोहिणी चैव। खदिरावघातककुभरोहीतकलोध्रकुटजधवनिम्बाः सप्तच्छदकरवीराः शस्यन्ते स्नानपानेषु। जलवाप्यलोहकेशरपत्रप्लवचन्दनं मृणालानि भागोत्तराणि सिद्धं प्रलेपनं पित्तकफकुष्ठे। यष्ट्याह्वलोध्रपद्मकपटोलपिचुमर्दचन्दनरसाश्च स्नाने पाने च हिताः सुशीतलाः पित्तकुष्ठिभ्यः। आलेपनं प्रियङ्गुर्हरेणुकावत्सकस्य च फलानि सातिविषा च ससेव्या सचन्दना रोहिणी कटुका। तिक्तघृतैर्धौतघृतैरभ्यङ्गो दह्यमानकुष्ठेषु तैलैश्चन्दनमधुकप्रपौण्डरीकोत्पलयुतैश्च। क्लेदे प्रपतति चाङ्गे दाहे विस्फोटके सचर्मदले शीताः प्रदेहसेका व्यधो विरेको घृतं तिक्तम्। खदिरघृतं निम्बघृतं दार्वीघृतमुत्तमं पटोलघृतं कुष्ठेषु रक्तपित्तप्रबलेषु भिषग्जितं सिद्धम्। त्रिफला त्वचोर्धपलिकाः पटोलपत्रै च कार्षिकाः शेषाः कटुरोहिणी सनिम्बा यष्ट्याह्वा त्रायमाणा च। एष कषायः साध्यो दत्त्वाद्विपलं मसूरविदलानां सलिलाढकेष्टभागे शेषे पूतो रसो ग्राह्यः। ते च कषायेष्टपले चतुष्पलं सर्पिषश्च पक्तव्यं यावत् स्यादष्टपलं शेषं पेयं ततः कोष्णम्। तद्वातपित्तकुष्ठं विसर्पं वातशोणितं प्रबलं ज्वरदाहगुल्मविद्रधि विभ्रमविस्फोटकान् हन्ति। निम्बपटोलं दार्वीन् दुरालभान् तिक्तरोहिणीन् त्रिफलां कुर्यादर्धदलांशं पर्पटकं त्रायमाणाय च। सलिलाढकसिद्धानां रसेष्टभागस्थिते क्षिपेत्पूते चन्दनकिराततिक्तकमागधिकास्त्रायमाणाय च। मुस्तं वत्सकबीजं कल्कीकृत्यार्धकार्षिकान् भागान् नवसर्पिषश्च षट्फलमेतत् सिद्धं घृतं पेयम्। कुष्ठज्वरगुल्मार्शो ग्रहणी पाण्ड्वामयश्वयथुहारी पामाविसर्पपीडका कण्डूमदगण्डनुत्सिद्धम् इति तिक्तषट्फलकं घृतम्। सप्तच्छदं प्रतिविशां शम्पाकं तिक्तरोहिणीं पाठां मुस्तमुशीरं त्रिफलां
पटोलपिचुमर्दपर्पटकम् धन्वयवासै चन्दनमुपकुल्यां पद्मकं हरिद्रे द्वे षड्ग्रन्थां सविशालां शतावरीं सारिवे चोभे वत्सकबीजै यासं मूर्वाममृताङ्किराततिक्तै च कल्कान् कुर्यान्मतिमान् यष्ट्याह्वन् त्रायमाणाय च कल्कश्चातुर्भागो जलमष्टगुणं रसोऽमृतफलानां द्विगुणो घृतात् प्रदेयस्तत्सर्पिः पाययेत् सिद्धम् कुष्ठानि रक्तपित्तप्रबलान्यर्शांसि रक्तवाहिनी विसर्पमम्लपित्तं वातासृक्पाण्डुरोगै च विस्फोटकान् सपामान् उन्मादं कामलाञ् ज्वरं कण्डूं हृद्रोगगुल्मपीडका असृग्दरं गण्डमालाञ् च हन्यादेतत्सर्पिः पीतं काले यथा बलं सद्यः योगशतैरप्यजितान् महाविकारान् महातिक्तम् इति महातिक्तकं घृतम् दोषे हृते पनीते रक्ते बाह्यान्तरे कृते शमने स्नेहे च कालयुक्ते न कुष्ठमनुवर्तते साध्यम् खदिरस्य तुलाः पञ्च शींशपासनयोस्तुले तुलार्धाः सर्व एवैते करञ्जारिष्टवेतसाः पर्पटः कुटजश्चैव वृषः कृमिहरस्तथा हरिद्रे कृतमालश्च गुडूची त्रिफला त्रिवृत् सप्तपर्णश्च संक्षुण्णा दशद्रोणेषु वारिणः अष्टभागावशेषन्तु कषायमवतारयेत् धात्रीरसं च तुल्यांशं सर्पिषश्चाढकं पचेत् महातिक्तककल्कैस्तु यथोक्तैः फलसम्मितैः निहन्ति सर्वकुष्ठानि पानाभ्यङ्गनिषेवणात् महाखदिरमित्येतत् परं कुष्ठविकारनुत् इति महाखदिरं घृतम् प्रपतत्सु लसिका प्रसृतेषु गात्रेषु जन्तुजग्धेषु मूत्रं निम्बविडङ्गे स्नानं पानं प्रदेहश्च वृषकुटजसप्तपर्णाः करवीरकरञ्जनिम्बखदिराश्च स्नाने पाने लेपे कृमिकुष्ठनुदः स गोमूत्राः पानाहारविधाने प्रसेचने धूपने प्रदेहे च कृमिनाशनं विडङ्गं विशिष्यते कुष्ठः खदिरः एडगजः सविडङ्गो मूलान्यारग्वधस्य कुष्ठानाम् उद्दालनं श्वदन्ता गोष्ववराहोष्ट्रदन्ताश्च एडगजः सविडङ्गो द्वे च निशे राजवृक्षमूलै च कुष्ठोद्दालनमग्र्यं सपिप्पलीपाकलं योज्यम् श्वित्राणां सविशेषं योक्तव्यं सर्वतो विशुद्धानां श्वित्रे संसनमग्र्यं मलपूरस इष्यते स गुडः तं पीत्वा सुस्निग्धो यथा बलं सूर्यपादसन्तापं संसेवेत विरिक्तस्त्यहं पिपासुः पिबेत्पेयाम् श्वित्रेऽङ्गे ये स्फोटा जायन्ते कण्टकेन तान् भिद्यात् स्फोटेषु विसृतेषु प्रातः प्रातः पिबेत् पक्षम् मलपूमसनं प्रियङ्गुं शतपुष्पाणि चाम्भसा समुत्क्वाथ्य पालाशं वा क्षारं यथा बलं फाणितोपेतम् यच्चान्यत्कुष्ठघ्नं श्वित्राणां सर्वमेव तच्छस्तं खदिरोदकसंयुक्तं खदिरोदकपानमग्र्यं वा समनः शिलं विडङ्गं कासीसं रोचनां कनकपुष्पीं श्वित्राणां प्रशमार्थं ससैन्धवं लेपनं दद्यात् कदलीक्षारयुतं वा खरास्तिदग्धं गवां रुधिरयुक्तं हस्तिमदाध्युषितं वा मालत्याः कोरकक्षारम् नीलोत्पलं सकुष्ठं
ससैन्धवं हस्तिमूत्रपिष्टं वा मूलकबीजावल्गुजलेपः पिष्टो गवां मूत्रे काकोदुम्बरिका वा सावल्गुजचित्रका गवां मूत्रे पिष्टा मनःशिला वा संयुक्ता बर्हिपित्तेन लेपः किलासहन्ता बीजान्यावल्गुजानि लाक्षा च गोपित्तमञ्जने द्वे पिप्पल्यः काललोहरजः शुद्ध्या शोणितमोक्षैर्विरूक्षणैर्भक्षणैश्च सक्तूनां श्वित्रं कस्यचिदेव प्रणश्यति क्षीणपापस्य दारुणैचारुणं श्वित्रं किलासन्नामभिस्त्रिभिः विज्ञेयं त्रिविधं तच्च त्रिदोषं प्रायशश्च तत् दोषे रक्ताश्रिते रक्तं ताम्रं मांससमाश्रिते श्वेतं मेदः श्रिते श्वित्रं गुरुतच्चोत्तरोत्तरम् यत्परस्परतो भिन्नं बहु यद्रक्तलोमवत् यच्च वर्षगणोत्पन्नं तच्छ्वित्रं नैव सिद्ध्यति अरक्तलोमतनु यत् पाण्डुनातिचिरोत्थितं मध्यावकाशे चोच्छूनं श्वित्रं तत्साध्यमुच्यते वचांस्य तथ्यानि कृतघ्नभावो निन्दासुराणां गुरुधर्षणै च पापक्रियापूर्वकृतै च कर्म हेतुः किलासस्य विरोधि चान्नम् तत्र श्लोकाः हेतुर्द्रव्यलिङ्गं विविधं येषु चाधिका दोषाः कुष्ठेषु दोषलिङ्गं समासतो दोषनिर्देशः साध्यमसाध्यं कृच्छ्रं कुष्ठं कुष्ठापहाश्च ये योगाः सिद्धाः किलासहेतुर्लिङ्गं गुरुलाघवं तथा शान्तिः इति संग्रहः प्रणीतो महर्षिणा कुष्ठनाशनेऽध्याये स्मृतिबुद्धिवर्धनार्थं शिष्याय हुताशवेशाय इत्यग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते चिकित्सितस्थाने कुष्ठचिकित्सितं नाम 7मोऽध्यायः।